इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः सुनील जोशी। आदौ मुख्य वार्ताः। बिहारे एनडीए इति राष्ट्रिय जनतांत्रिक संयुतेः प्रशासनम् साम्रेडम् बहुमतौ पूर्वकम् प्रशासने समारूढम्। त्रिचत्वारिंशद् उत्तर द्विशत सदस्यात्मिकायाम् विधानसभायाम् अस्याम् सपादैक शतासनानि विजित्य एनडीए इति राष्ट्रिय जनतांत्रिक संयुत्या पूर्ण बहुमतम् अधिगतम्। भारतीय जनता पार्टीति दलेन एकादश राज्येषु विधानसभानाम् उपनिर्वाचनेषु अपि अधिगतम् बहुमतम्। मध्यप्रदेशे अष्टाविंशत्यासनेषु एकोनविंशत्यासनानि विजितानि भाजपा दलेन। प्रधानमन्त्रिणा नरेन्द्र मोदिना विकास पक्षे निर्णायक जनमत प्रदर्शनार्थं मतदातृभ्यः कार्तज्ञं प्रकाशितम्। प्रधानमन्त्री अद्य वीडियो कॉन्फ्रेंसिंग इति दृश्य श्रव्य माध्यमेन कटके आयकर अध्यर्थनीय न्यायाधिकरणस्य अत्याधुनिक परिसरं उद्घाटितम्। देशे कोविड संक्रमणतः स्वस्थी भूयमानानां परिमिति समेध्य प्रतिशतं 97.92% जाता। केन्द्र प्रशासनेन ऑनलाइन इति अन्तर्जालीय वार्ताः दृश्य श्रव्य कार्यक्रमान् च सूचना प्रसारण मन्त्रालयस्य अधीनीकर्तुम् आदेशाः प्रख्यापिताः। कोविड 19 महामारीं विरुध्य समस्तमपि राष्ट्रम् एकीभूय युध्यति। भवन्तोऽपि निज सुरक्षा दिशा अस्माभिः साकम् सुरक्षोपायानां संकल्पं स्वीकुर्युः। मुखावरकं सन्धारयन्तु। सामाजिक सुरक्षित दौर्यं परिपालयन्तु। हस्तौ मुखं च स्वच्छी कुर्वन्तु। वार्ताः विशदीकृत्य। बिहारे राष्ट्रिय जनतांत्रिक संयुतिः पुनरपि प्रशासने यथावस्थमेव अग्रे प्रवर्तयिष्यति। अनया संयुत्या त्रिचत्वारिंशद् उत्तर द्विशत सदस्यात्मिकायाम् अस्याम् विधानसभायाम् पूर्ण बहुमतम् अधिगतम् अस्ति। एनडीए संयुत्या तत्र सपादैक शतासनानि सन्ति विजितानि। तत्रैव विपक्षिणा महासंयुत्या 10.1% एव प्राप्तानि। अन्यदलेश्च 8 विजितानि। अस्माकं वार्ताहरो वर्णयति यत् बिहारे भाजपा दलस्य नेतृत्वे एनडीए संयुत्या प्रशासनं पुनः रचिष्यते। तत्रैव आरजेडी दलस्य कांग्रेस दलस्य जेडीयू दलस्य च आसनानि 15.2 वर्षे संजात विधानसभा निर्वाचनानाम् अपेक्षया न्यूनीभूतानि। 95.1% वर्षात् परं राज्ये वामो दलानां सम्प्रति सर्वोत्तम प्रदर्शनं दृष्टिपथम् आयातम्। महासंयुतौ सम्मिलितैः सीपीआई सीपीएम सीपीआई एमएल चेति दलैः 31 आसनेषु 16 साफल्यम् अधिगतम्। असदुद्दीन ओवैसी इत्यस्य AIMIM इति दलेन अस्मिन् पर्याये 5 अधिगतानि। निर्वाचन संगरे युध्यमानेषु 23 मन्त्रिषु 14 मन्त्रिभिः विजयश्रीः अधिगता। 9 विजयश्रीः पराजिता। 660 प्रत्याशिनः ऐदम् प्राथम्येन नियुध्य निर्वाचनम् अपि विजितम्। एलजेपी दलेन 1 एव आसनं विजितम्, किन्तु अमुना 42 आसनेषु हानिः जनिता। एलजेपी दलस्य प्रत्याशिनाम् उपस्थिति कारणेन सर्वाधिकतया जेडीयू दलाय 36 आसनानां, वीआईपी दलाय 4 आसनानां, भाजपा दलाय च 1 हानिर्जाता। भूपेन्द्र कुशवाहा इत्यस्य आरएलएसपी दलेन 4.1% न कस्मिन्नपि साफल्यम् अधिगतम्। भारतीय जनता पार्टी इति दलेन 11 राज्येषु विधानसभायाः संजातेषु 58 आसनेषु उपनिर्वाचनेषु बृहती सफलता अर्जिता। दलेन मध्यप्रदेशे विधानसभायाः 28 आसनेषु संजाते उपनिर्वाचने 21 आसनानि विजितानि। 9 आसनेषु कांग्रेस दलस्य प्रत्याशिनः विजयश्रियम् अधिगतवन्तः।
अष्टादशोत्तर द्विसहस्रतमे वर्षे विधानसभा निर्वाचनेषु एतेषु आसनेषु सप्तविंशतिः आसनानि कांग्रेस दलस्य पार्श्वे आसन। राज्येस्मिन् उपनिर्वाचन परिणामाः कतिपय कारणैः महत्वपूर्णाः सन्ति। एतद्द्वारा विधानसभायां भारतीय जनता पार्टी इति दलसदस्यानां संख्या आहत्य सप्तोत्तरैकशततः विवर्ध्य षड्विंशत्युत्तरैकशतं जाता। उत्तर प्रदेशे प्रशासनारूढेन भाजपा इति दलेन विधानसभायाः सप्तासनानां कृते समनुष्ठिते उपनिर्वाचने षडासनानि विजितानि। आसनम् एकं समाजवादी पार्टी इति दलपक्षे गतम् अस्ति। मुख्यमन्त्रिणा योगी आदित्यनाथेन उपनिर्वाचने दलस्य सफलतायै प्रधानमन्त्रिणे श्रीनरेन्द्र मोदिने आभारः व्यक्तीकृतः। गुजरात राज्ये भाजपा इति दलेन अष्टासनानां कृते संजाते उपनिर्वाचने सर्वाणि आसनानि विजितानि। तेलंगाना राज्ये संजाते विधानसभायाः उपनिर्वाचने भाजपा इत्यस्य दलस्य एम रघुनंदन राव इत्यनेन डुब्बाक आसनं विजयश्रिया सह प्राप्तम्। कर्नाटक राज्ये भाजपा इति दलेन आर आर नगर किंच सिरा इति आसनद्वयं विजितं वर्तते। मणिपुर राज्ये प्रशासनारूढेन भाजपा इति दलेन पञ्चासनेषु चतुरासनानि सन्ति विजितानि। एकस्मिन् आसने निर्दलीयः एकः विजयी अभूत्। नागालैंड राज्ये आसनद्वये एकम् आसनं नेशनल डेमोक्रेटिक प्रोग्रेसिव पार्टी इति दलेन, एकञ्च आसनं निर्दलीयेन प्रत्याशिना विजितम्। छत्तीसगढ़ राज्ये प्रशासनारूढेन कांग्रेस इत्यनेन दलेन मरवाही विधानसभासनाय संजाते उपनिर्वाचने विजयः समर्जितः। झारखण्ड राज्ये एकासने कांग्रेसस्य अपरे च आसने झारखण्ड मुक्ति मोर्चा इति दलस्य प्रत्याशी विजयी अभूत्। ओडिशा राज्ये बीजु जनता दलेन विधानसभायाः उपनिर्वाचने आसनद्वयं सुनिश्चितीकृतं विजयेन साकम्। ओडिशायाः कटके आईटीएटी इति आयकर अध्यर्थनीय प्राधिकरणस्य नवनिर्मिते अत्याधुनिक कार्यालयस्य आवासीय परिसरस्य च उद्घाटन कार्यक्रमे प्रधानमन्त्रिणा प्रदत्तं सम्बोधनम् असौ न्यगादीत् यत् अद्य भारतं विश्वस्मिन्नपि विश्वे तेषु प्रचितेषु मितेषु देशेषु समाविशति यत्र करदातॄणाम् अधिकाराः कर्तव्यानि च कोडिफाई इति कृतानि सन्ति, तच्च विधित्वेन मान्यतां नीतम् अस्ति। करदातॄणां करसमाहर्तॄणां च मध्ये मिथो विश्वास प्रवर्तनार्थं पारदर्शितायै च अयं बृहत्पादक्षेपः वर्तते। उपराष्ट्रपतिना श्री एम वेंकैया नायडुना वीडियो कॉन्फ्रेंस इति दृश्यश्रव्य माध्यमेन अद्य द्वितीय राष्ट्रिय जल पुरस्काराः प्रदत्ताः। अवसरेऽस्मिन् उपराष्ट्रपतिना प्रोदीरितं यत् जलम् एकं दुर्लभं प्राकृतिकं संसाधनं विद्यते, यत् जीवनस्य आधारत्वेन खाद्य सुरक्षायै सतत विकासाय च आवश्यकं वर्तते। स्वकीये ट्वीट संदेश श्रृंखलायां श्री नायडू वर्यः उक्तवान् यत् अस्माकं उत्तरदायित्वं वर्तते यत् वयम् एतत् सीमितं महार्घं च संसाधनं रक्षितुं सर्वे आवश्यकाः पादक्षेपाः उत्थापिताः सन्ति। तेन सर्वोत्कृष्ट पुरस्काराय तमिलनाडु राज्याय शुभकामनाः प्रदत्ताः। महाराष्ट्र राज्यं द्वितीयं, राजस्थान राज्यं च तृतीय पुरस्कारं प्राप्तवन्तौ। देशे कोविड 19 संक्रमणतः स्वस्थी भूयमानानां परिमितिः समेध्य प्रतिशतं 0.79 जातास्ति। विगत चतुर्विंशति होरासु 50,000+ कोविड संक्रमण ग्रस्ताः सन्ति स्वस्थीभूताः। स्वास्थ्य परिवार कल्याण मन्त्रालयः ब्रूते यत् देशे कोविड 19 संक्रमणतः स्वस्थी भूयमानानां संख्या 80,00,000+ जातास्ति। प्रधानमंत्री श्री नरेन्द्र मोदी वियतनाम देशस्य च प्रधानमंत्री श्वः 17 आसियान भारत शिखर सम्मेलनस्य सहाध्यक्षतां करिष्यतः। भारतीय सैन्य बलेन बांग्लादेशस्य सैन्य बलाय 20 अश्वाः 10 शुनकाः उपायनीकृताः। बेनापोल पेट्रापोल एकीकृत निरीक्षण स्थात्रे एकस्मिन् समारोहे तेभ्य एते उपहाराः ह्यः समर्पिताः। इति वार्ताः।